Rigveda Samhita, the instruments of action. This section extends the focus to the instruments of action, such as the bow and the chariot, seeking their consecration. These tools are not merely physical objects, but the means by which resolute becomes effective. Agni is asked to sanctify these implements so they are aligned with the cosmic order during use. The hymns take a clear position, asking that the righteous prevail and that hostile forces are turned back. The Vishwadevas are also invoked as a collective presence, affirming that the power ensuring victory is the entire divine order acting in unison. The focus remains on the alignment of human action with divine support. ಋಗ್ವೇದ ಸಂಹಿತ ಸಂಕಲ್ಪದ ಪವಿತ್ರ ಧನುಸ್ಸು ವೈದಿಕ ಚೇತನದ ಪವಿತ್ರ ದೃಷ್ಟಿಯು ಈಗ ಕರ್ಮದ ಸಾಧನಗಳತ್ತ ತಿರುಗುತ್ತಿದೆ. ಎಳೆಯಲ್ಪಟ್ಟ ಧನುಸ್ಸು, ಸಿದ್ಧವಾಗಿರುವ ಬಾಣ ಮತ್ತು ಜೀವನದ ಪ್ರತಿಯೊಂದು ಉದ್ದೇಶವನ್ನು ದಿವ್ಯ ಸಂಕಲ್ಪದೊಂದಿಗೆ ಆಶೀರ್ವದಿಸುವ ಕ್ಷಣವಿದು. ನಾವು ಈಗ ಮಹರ್ಷಿ ಭರದ್ವಾಜರ ಸಂಕಲ್ಪದ ಹೃದಯವನ್ನು ಪ್ರವೇಶಿಸುತ್ತಿದ್ದೇವೆ. ಇಲ್ಲಿ ಪ್ರತಿಯೊಂದು ಕ್ರಿಯೆಯೂ ಪವಿತ್ರೀಕರಿಸಲ್ಪಟ್ಟಿದೆ ಮತ್ತು ಪ್ರತಿಯೊಂದು ಗುರಿಯೂ ಸತ್ಯದೊಂದಿಗೆ ಸಮನ್ವಯಗೊಂಡುಗೆ. ಹೀಗೆ ಸಾಧಕನ ಈ ಮಾರ್ಗವು ಒಂದು ಪವಿತ್ರ ಕೌಶಲವಾಗಿ ಮಾರ್ಪಡುತ್ತದೆ. ಇಲ್ಲಿ ವಿಜಯವನ್ನು ಕೇವಲ ಗೆಲುವಿನಿಂದ ಅಳೆಯಲಾಗುವುದಿಲ್ಲ, ಬದಲಿಗೆ ಗುರಿಯೊಂದಿಗಿನ ಹೊಂದಾಣಿಕೆಯಿಂದ ಅಳೆಯಲಾಗುತ್ತದೆ. ಬಿಲ್ಲುಗಾರನ ದೃಷ್ಟಿ ಸ್ಪಷ್ಟವಾಗಿದ್ದಾಗ, ಕೈಗಳು ಸ್ಥಿರವಾಗಿದ್ದಾಗ ಮತ್ತು ಉದ್ದೇಶವು ಅತ್ಯಂತ ಶುದ್ಧವಾಗಿದ್ದಾಗ ಮಾತ್ರ ಬಾಣವು ತನ್ನ ಗುರಿಯನ್ನು ನಿಖರವಾಗಿ ತಲುಪುತ್ತದೆ. ಪರಮಭಕ್ತಿಯಿಂದ ನಿಮ್ಮ ಸಂಕಲ್ಪದ ಧನುಸ್ಸನ್ನು ಎಳೆಯಿರಿ. ನಿಮ್ಮ ಜೀವನದ ಬಾಣವು ಸತ್ಯದ ಹಾದಿಯಲ್ಲಿ ಸಾಗಲಿ. ಸೂರ್ಯದೇವನವರನ್ನು ಆಕಾಶದಾದ್ಯಂತ ಮಾರ್ಗದರ್ಶನ ಮಾಡುವ ಅದೇ ಬ್ರಹ್ಮಾಂಡದ ಶಕ್ತಿಯು ನಿಮ್ಮ ಪ್ರತಿಯೊಂದು ಗುರಿಯನ್ನು ಆಶೀರ್ವದಿಸಲಿ. ಶ್ರೀಗುರುಭ್ಯೋ ನಮಃ. ಹರಿಃ ಓಂ. अर्वाग्रहणम् विश्ववारन्तमुग्नेन्द्रयुक्तासो हरयो वहन्तु कीरिश्चिद्धित्वाः ते सर्वान् धीमहीवतमादस्ते अद्य रोद्रोणेहरजः कर्मात्मन्पुराणासज्जयन्तो अभूवन् इन्द्रो अस्य पूर्व्यः परीयाद्युक्षोमदस्य सौम्यस्य राजा आदस्रानादस्तवसानमच्छेन्द्रम् सुजापे रक्षासो अश्वाः अभिस्रवरिज्यन्तो वहे जन्नो जिन्मवायोरमृतमिदस्येत् वरिष्ठोऽस्य दक्षिणामियर्तीन्द्रो मघोनाम् तु विगोर्विगमः यया वज्रिमः पर्यास्यम्भो मघाचार्यज्ञोदयसेवि सूरीन् इन्द्रो वाजस्य स्थवीरस्य दातेन्द्रो गीर्भिर्वर्धताम् वृद्धमाः इन्द्रो वृत्रम् अनिष्टोऽस्तु तद्वाता सूरिः प्रेणति तूतूजानः अपादितवुदूरश्चित्रतमो महीम् बर्हद्युमतीमिन्द्राहूतिम् अन्यासीम् धीतिम् दैव्यस्य यामञ्जनस्य राजिम् वानते सुदानोः दूराच्चिदावासतो अस्य कर्णाघोषादिन्द्रस्य रञ्जति ब्रुवाणः जेयमेनम् देवभूतिर्वृत्याम् मद्या अगिन्द्रविजयविच्यमाना तम्बोधियापरमया पुराजामजरविन्द्रमभ्यादोषकैः ब्रह्मादिगयोदधिरे तमस्मिन्महांशस्तोभो अधिवर्धनिन्द्रे वर्धाद्यम् यज्ञमुतसोपविन्द्रम् वर्धाद्ब्रह्मगिरमुक्थाजमन्न वर्धाहीनवृषसोजामन्नक्तोर्वर्धान्मासाः शरदोज्यावैन्द्रम् येवाजिज्ञानम् सहसे असामिवावृधानम् राधसे च श्रुताय महामुग्रमवासे विप्रनूनमाविवासे मवृत्रतूर्येषु मन्त्रस्य कवेर्दिव्यस्य वह्नेर्विप्रमन्मनोवचनस्य मध्वाः
अपानस्तस्य जनस्य देवेणो युवस्य गणते गो अग्राः अयमोदानः पर्यद्री मुस्रार्गदेभिर्विदयुज्योजानः रुजदरुग्नाम्बिफलस्य दानम् पणीर्वजोभिरभ्योदलिन्द्राः अयम् ज्योदयदद्युतोऽब्जा अक्तोन्दोरावस्तोः शरदैन्दोरिन्द्र इमम् केतुमादधर्णोचिगन्धाम् सुचीजन्मनभुटश्चकार अयम् रोजयदरुचोरुचानो ओयम् वासयद्वेदेन पूर्वीः अयमीयदरितयुग्भिरस्वैः स्वर्विदानाभीनाचरणविप्राः नो गृह्णानोगृह्णते प्रत्रलाजन्निरप्यन्ववसुदेयाय पूर्वीः अपवोषधीरसुनादहानिकार्वतोर्नृतसेरिः इन्द्रपिबतुभ्यम् सुतोमदायावस्य हरीमुदासखाय उदप्रगाय गण आनिषज्जाथा यज्ञाय गणते वयोधाः अस्य विभयस्य यज्ञान इन्द्रपदाय क्रत्वे अवीवो विरप्सिन् समूते कापो नरापो अद्रिन्द्रम् समह्यन् पीतजे समस्मै समिद्धे अग्नौ सुतयन्द्रसो महात्वा वहन्तु खराजो बलिष्ठाः स्वायतामनसाजो हबीबीन्द्राय सुभिताय महेनाः आयाहितस्वतु सताय याधेन्द्र महामनसा सोपपेयम् उपब्रह्माणि शृणव इमानोधाते यज्ञस्तन्वे एवयोधात् इन्द्रदिविवार्येयधृजयद्वास्वेतरयत्रवासि अतो नो यज्ञमवासे नियुत्वान् सजोषाः पाहि गिर्वणो मरुद्भिः अहेलमानमुपायाहि यज्ञम् तुभ्यम् भवन्त इन्द्रवस्तुदासाः गावो न वज्रेन् समोगो अच्छेन्द्रागाहि प्रथमो यज्ञियानाम् याते कारुत्सुकृताया वरिष्ठाय यासस्वत्पिबसि मध्वपूर्णिम् तया पाहि प्रते अध्वर्युरस्तात्सन्ते वज्रो वर्धतामिन्द्रकव्युः येषद्ग्रप्सो वृषभो विश्वलोपलिन्द्राय वृष्णे समकारि सोमाः एतम् वीव हरिवस्थातनुग्रयस्य जीवे प्रतिभियस्ते अन्नम् सुतः सोमो असूदादिन्द्रवस्यानयम् देयांसि गिरिवेदनाय एदन्ति निर्बहुपायाहि यज्ञम् तेन विश्वास्तवीषीरावृणस्व वयामसित्तेन्द्रया ह्यर्वाननम् ते सोमस्तन्वे भवाति शतक्रतो वादयस्मासु तेषु प्रास्मावृतनासु प्रभिक्षो प्रत्यस्मै विपीषते विश्वानि विदुषे भर अरङ्गमाय जग्भजे पश्चाद्दध्वनेन रे येमेनम् प्रत्येतानस्तु मेभिः सोमपायमम् अमत्रेभिर्विजीषिणमिन्द्रम् सुतेभिरिन्दुभिः यदि सुतेभिरिन्दुभिः सोमेभिः प्रतिभूषत वेदाभिः स्वस्य मेधीरो धृषत्तम् तमिरेषते अस्मायुगन्धसोद्धर्यो प्रभरासुतम् कुपित्समस्य जेन्यस्य सर्धातोऽभिसस्तेरवस्तुरत् यस्यत्यच्छम्बरम् वदे दिवो दासाय रन्धयाः अयम् स सोमा इन्द्रते सुतः पिब यस्य तीव्रसुतम् वदम् मध्यमन्तम् च रक्षसे अयम् स सोमा इन्द्रते सुतः पिब यस्य गा अन्तरस्मानो मदे दृढा अपादृजः अयम् स सोमा इन्द्रते सुतः पिब यस्य मन्दानो अन्धसो माघो नन्दऋषे समाः अयम् स सोम इन्द्रते सुतः पिब यो राजिवोरिन्दमो योद्युम्नैर्द्युम्नवत्तमः
सोमस्तुतस्त इन्द्रतेऽस्ति स्वधापते मदाः यः शग्वस्तु विसग्पदे राजो दामावादीनाम् सोमस्तुतस्त इन्द्रतेऽस्ति स्वधापते मदाः येन वृद्धो न शवदातुरो न स्वाभिरोचिभिः सोमस्तुतस्त इन्द्रतेऽस्ति स्वधापते मदाः यमूवो अप्राहणम् गृणीषे सपसस्पतिम् इन्द्रम् विश्वासाहम् नरम् मङ्गिष्टम् विश्वदर्शनिम् यम् वर्धयन्तीर्गिरःपतिम् तुलस्य राधसः तमिन्वस्य रोदसी देवी सुष्ठम् सपर्यतः तद्वामुक्तस्य बर्हणेन्द्रायो वस्त्रणीषणि विपोनयस्योदयोऽपि यद्रोहन्ति सक्षिताः अभिदक्षम् मित्रो नवीयान्पमानो देवेभ्यो वस्यो अचैत् सतवास्थौलाभिर्धौतरीभिर्विष्यापाजिरभवत्सखिभ्यः तस्य प्रतिवेदाः वायुसृजेमनाम् सुदेवासो अक्रन् तथा नो नाम महोवचोभिर्वपुर्दृशयेभ्येन्यो व्यावः युमत्तमम् दक्षम् देह्यस्मे देभाजनानाम् पूर्वीररातीः वर्षीयो वयः कृणयसचेभिर्धनस्य सातामस्माविद्धि इन्द्रदुभ्यमिन्नाघवन्न भूमवयम् धात्रे हरिभोमाविवेनः न कैराभिर्ददृशेमत्यत्रा किमङ्करध्वजोदनम् त्वाहुः माजस्वाने वृषभनोररीधामाते रेवतः सख्येरीषाम पूर्वेष्ट इन्द्रनिश्चिधोजनेरुजह्यसश्वे प्रबृहाप्रेणतः उदभ्राणीतस्तनयन्नियत्तेन्द्रो राधांस्यस्यानिगव्याः त्वमादिप्रतिमः कारुधायामात्वा दामान आदाभन्मघोनाः अध्वर्यो वीरप्रमहे सुदानामिन्द्राय भरसह्यस्य राजा यः पूर्व्याभिरुतनूतनाभिर्गेर्भिर्वा वृधे गृह्णतामृषीणाम् अस्य मदे पुरुवर्पांसि विद्वानिन्द्रो वृत्राण्यप्रतीजघार तमप्रहोषिमधूमन्तमस्मै सोमम् वीराय शिप्रणे मध्ये पादासुतमिन्द्रो अस्तु सोमम् हन्ता वृत्रम् वज्रेण मन्दसानः गन्ता यज्ञम् परावतश्चिदच्छावसुद्धीनामाविताकारुधायाः इदम् जगत्पात्रमिन्द्रपाठमिन्दस्य प्रियममृतमपायि मत्स्यत्यथा सौमनसाय देवम् या अस्मद्वेषो युजवद्यम् गाः येनामम् दानो जगिसूरशत्रूञ्चामिमजामिमघवन्नमित्रान् अभिषेणाम् अभ्या आदेदीसानाम् पराजयिन्द्रप्रवीणा जगी च आदष्ट्वा रोमघवन्निन्द्रवृत्स्वा अस्मभ्यम् महिवरीवः सुगङ्गाः अपाम् तोकस्य तनयस्य जेष इन्द्रसूरीन्द्रेणिष्मानो अर्धम् आत्वाहयो वृषाणो युजाना वृषारथासो वृषारस्मजोत्याः अस्मत्रान्तो वृषाणो वज्रवाहो विष्णे मदाय सुयुजो वहन्तु आदे वृषन् वृषाणो द्रोणमस्तर्घृतपृषोर्मयो मदन्तः इन्द्रप्रदभ्यम् वृषाभिः स्तुतानाम् वृष्णे भरन्ति वृषभाय सोमम् वृषासि दिवो वृषभः पृथिव्या वृषा सिन्धूनाम् वृषभस्तियानाम् वृष्णे दयन्तर्वृषभपीवाय स्वादूरसो मधुपेजोपराय अयम् देवः सहसाजायमान इन्द्रेण युजा परिमस्तभायते अयम् स्वस्य पितुराजुधानीन्दूरमुष्णादसीवस्य मायाः अयमागृणो दुषसः सुपत्नीरयम् सूर्ये अदधा ज्योतिरन्तः अयम् त्रिधातु दिविरोचनेषु त्रिदेषु विन्दनमृतम् निगूढम्
अयम् द्यावा पृथिवी विष्कभाजदयम् रथमयमत्सप्तरश्मिम् अयम् गोषुसच्चा भक्वमन्तः सोमो दाधारदसा इन्द्रमुत्सम् यानयत्परावतः सुनीति दुर्वसंयदुम् इन्द्रः स नो युवासखा अभिप्रेचिद्वजो दधदनासुनाचिदर्वता इन्द्रो जेता हितम् धनम् महीलस्य प्रणीतयः पूर्वीरुतप्रशस्तयः नास्य क्षीयन्तभूतयाः सखायो ब्रह्मवाघसेर्च तप्रजगायत स हि न प्रमातिर्मही त्वमेकस्य वृत्रहन्नभिता द्वयोरसि कृते दृशे यथा वयम् न यसीद्वदिद्विषः कृणोष्युक्थशंसिनाः नृभिः सुवीरावुच्यसे ब्रह्माणम् ब्रह्मवाघसङ्गीर्भिः सखाय मृग्मियम् त्वान्न दोहये भुवे यस्य विश्वानि हस्तयो रुचिर्वसूनिद्भिदा वीरस्य वृतनाशः विदृढानि चिदद्रिभोजनानाम् सजीपते बृहमाजानानत समुत्वा सत्यसोमपा इन्द्रवाजानाम् पते अहूमहिस्रभस्य वाह तमुत्वाजः पुरासीथयो वा नूनम् हिते धने हव्यश्वश्रुधीहवम् धीभिरर्वद्भिरर्वतो वाजाङ्गिन्द्रस्रवाय्यान् त्वया ज्येष्महितम् धनम् अभूर्वीरगिर्वणो महा इन्द्रधने हिते भरे विदन्तसाय्याः यातभूतिरवित्रहन्मक्षूजवस्तमासति तया नो हि नुहीरथम् सरथेन रथितमोऽस्माकेनाभियुग्मना जेषी जिष्णो हितम् धनम् ययेकयित्तमुष्टिः कृष्टीनाम् विचर्षणिः प्रतिर्जज्ञे वृषक्रतुः योगेणतामिदासी चाभिरूति शिवः सखा सत्त्वन्न इन्द्रमृळय धृष्वभद्रङ्गभस्त्यो रक्षो हत्यायवद्रिवः सा सहीष्ठा अभिस्पृशाः पत्रम् राजीनाम् युजम् सखायम् कीरिचोदनम् ब्रह्मवाहसमम् भुवे स हि विश्वानि पार्थिवान्येकोपसो निपत्यते गिर्वाणस्तमो अध्रीगुः स नो निगर्भिराप्रेण कामम् वाजेभिरश्विभिः गोमद्भिर्गोपते धृषत् तद्वो राजसुते स च गुरुहूताय सत्त्वने संयग्गवेन शाकिने न घावसुर्नियामते दानम् वाजस्य गोमातः यत्सीमुपस्रवद्गिराः पुरुषस्य प्रयुव्रजम् गोमन्तम् दस्युहागमत् शचीभिरपनो वरत् युमावुत्वा सतक्रतोभिप्रणो नुभुर्गिराः इन्द्रवत्सन्न मातराः दूनासम् सख्येन्द्रवदौरशिवीरगव्यते अश्वो अश्वायते भाव समन्दस्वाह्यन्धसो राधसे तन्वामहे न स्तोतारम् विदेकरः इमावुत्वा सुते सूते नक्षन्ते गिर्वणो गिराः वत्सङ्गावानधेनवाः पुरोतमम् पुरूणाम् स्तोत्रीणाम् विवाचि वाजेभिर्वाजयताम् अस्माकमिन्द्रभूतु ते स्तोमो वायुष्ठो अन्तमः अस्मान् राजे महेहीनो अधिबृहः पानीनाम् वर्षिष्ठे मूर्धन्यस्तात् पुरः कक्षो न गाङ्ग्यः यस्य वायोरीवद्रवद्भद्रादिः सहस्रिणी सद्यो दानाय मङ्घ्राते
तत्सु नो विश्वे अर्यासुरा गृणन्ति कारवाः भृगुम् सहस्रसातमम् सूर्यम् सहस्रसातमम् त्वामिद्धि हवामहे सातावाजस्य कारवाः त्वाम् ऋत्रेष्विन्द्रत्वाजिम्नरत्वाम् काष्ठाः सर्वतः सत्त्वम् नश्चित्रवज्रहस्त्वधिष्णया महस्तबालो अद्रिवः गावस्वम् रथ्यमिन्द्रसङ्गीरसप्तावाजम् न जिज्ञुषे यः सत्राः विचर्षनिरिन्द्रम् तम् होमहे भयम् सहस्रमुष्कतुवीणम् न सत्त्वते भवा समत्सु नो वृधे बाधसेजनान् वृषभेव मन्युनाघृषौ नीलरीजीषम अस्माकम् बोध्यपितामहाधने तनोष्वप्सु सूर्ये इन्द्रज्येष्ठम् नाभरम् गोजिष्ठम् बपूरिस्रवाः येनेमे चित्रवज्रहस्तरोदसी ओभेषुषि प्रप्राः त्वामुग्रमरासे दर्शनी सहम् राजन् देवेषु हूमहे विश्वासुनो विधुराविर्धनाव सौमित्रान् सुषान् कृधि यदिन्द्रनाभूषीष्वाम् च कृष्टिषु यद्वा पञ्चक्षिजीनाम् जुम्नमाभरसत्रावस्वान्यौम् स्यात् यद्वा दृक्षौमघम् दृह्या वाजने यत्पुरोगच्छविष्ण्यम् अस्मभ्यम् तद्वीरीहिरम् दृढाह्ये मित्रान् पृत्सु दुर्वमे इन्द्रत्रिधातु शरणम् त्रिवरोधम् स्वस्तिमत् छद्दिर्यच्छ मगमद्भ्यश्च मह्यम् च यावयादिद्युमेभ्यः एकम् यदा मनसा शत्रुमादभुराभिप्रघ्नन्ति धृष्णया अधस्मानो मघवन्निन्द्रगिर्वणस्तनूपानन्दामो भव अधस्मानो वृधे भवेन्द्र नायमवाजुधि यदन्तरिक्षे पतयम् जिवर्णिनो नित्यवस्तिग्ममूर्धानः यत्र शूरासस्तन्वो वितन्वते प्रिया शर्म पितॄणाम् अधस्मायच्छ तन्वे एतने च शब्दिरचित्तम् यावयद्वेषाः यदिन्द्रसर्गे अर्वादश्चोदयासे महाधने असमने अध्वनिवृजिने प्रतिशेना इव स्रवस्य सिन्धोरिव प्रवणासुजागतो यदि क्लोशमनुष्वनि आयेव यो न वर्वे दत्यामीषि गृहीता बाह्वोर्गवि स्वादुष्किलायम् मधूमाम् उदायम् तीव्रः किलायम् रसवाम् उदायम् उदोम् वा अस्य कविवान् समिन्द्रम् न कश्चन सहसाभयेषु अयम् स्वादुरिहमधिष्ठासयस्येन्द्रो वृत्रहत्ये ममाद पुरुणियच्छौत्नासंवरस्य विनपतिम् न वचते ह्यो अयम् मे भीत उदीयत्तिवाचमयमनीषामो सतीवाजीगः अयम् षडुर्वीरविनीतधीरोणयाभ्यो भुवनम् कच्छनारे अयम् स योपलिमानम् पृथिव्या भस्मानम् दिवो अरेणोदयम् सः अजम् पीयूरम् तिसृषु प्रवत्सु सोमो राधारोर्वा अन्तरिक्षम् अजम् वीदच्चित्रदिशीकवर्णः शुक्रसत्मना मुरसामणीके अजम् महान्महतास्कम्भनेनोद्यामस्तभ्नात् वृषभो मरुत्वान् दृषत्पीतकलशे सोममिन्द्रवृत्रः सूरसमदेव सूनाम् माध्यम् दिने सवनामृषस्वरगिस्थानो रजिमस्मासु धेहि इन्द्रप्रणः पुरजेतेव पश्य प्रणो नय प्रधानम् वस्यो अच्छ
भवासु पारो अयिपारजो नो भवासु नीति ऋतवामनीतिः उरुन्नो लोकमनूनेषु विद्वान् सर्वज्योतिरभयम् स्वस्ति ऋष्वाद इन्द्रस्थवीरस्य बाहूवस्थेयामशरणा बृहन्ताः वरिष्ठेन इन्द्रबन्धुरेधावरिष्ठयोः सदा भन्नस्वयोरा इषमावक्षीराम् वरिष्ठाम् मानस्तारीन्मघवन्राजो अर्यः इन्द्रमृणमह्यम् जीवातुमिच्छतोदयधियमयसो न धाराम् यत्किञ्चाहम् त्वाजुविदम् वदामि तज्जूरस्व कृधिमा देववन्तम् त्रातारवीन्द्रमविता रवीन्द्रम् हवे हवे सुभवम् सुरवीन्द्रम् वयामि शक्रम् पूर्वभूतमिन्द्रम् स्वस्ति नो मघवाधात्विन्द्राः इन्द्रः सुत्रामा स्वभाम् अवो विश्वमृळीको भवतु विश्ववेदाः बाधताम् त्वेषो अभयम् कृणोतु सुवीर्यस्य वद यस्याम तस्य भजम् सुमतौ यज्ञयस्यापि भद्रेधौ मनसे स्याम स्वभाम् इन्द्रो अस्मे आराच्चिद्वेगः स न तर्यूयोतु अपत्ये इन्द्रप्रवतो नोर्मिर्गिरो ब्रह्माणि नियुतो धवन्ते उरूनराधः सवना पुरोण्यपोगावज्रञ्जुवसे समिन्दूरे कयीम् सवत्कप्रीणात् को यजाते यदुग्रमिन्मघवा विश्वावेद् पाराविरप्रान्नन्यमन्यम् कृणोति पूर्वमपरम् सचीभिः शृण्वे वीरमुग्रमुग्रन्दमायन्नन्यमन्यमदिने नीयमानः येधमानद्विरुभयः स राजापूयते विषयिन्द्रो मनुष्यान् परा पूर्वेणाम् सख्यावृणक्ति विदत्तूराणो अपरेभिरेति अनानुभूतिरवधून् बालः पूर्वेरिन्द्रः शरदस्तर्दरीति रूपम् रूपम् प्रतिरूपो बभूवदस्य रूपम् प्रतिलक्षणाय इन्द्रो वाजाभिः पुरुरूपजीयते युक्ताह्यस्य हरयः शतादश जानो हरितारथे भूरित्वष्टे हराजति को विश्वाद्युरतः पक्ष आसत उदासीनेषु सूर्युः अगव्योतिक्षेत्रमाजन्मदेवा भुर्वी सती भूमिरम्भूरणाभूत् बृहस्पते प्रतीक्षित्सा गविष्ठा विच्छासते चरित्र इन्द्रवन्धाम् दिवे दिवे सदृशीरण्यमर्धम् कृष्णासेधतपसद्मनोजाः अहम् दासा वृषभोमस्नयम् दोदव्राजे भर्जिनम् संवारम् च अस्तोक इन्दुराधसस्त इन्द्रदशकोशयीर्दश भाजिनोदात् दिवोदासादधिभिग्वस्य राधस्वाम्भरम् वसु प्रत्यग्रभीष्म दशास्वान् दशकोशान् दशवस्त्राधिभोजन दशो हिरण्यपिण्डान् दिवोदासादशालिषम् दशरथान् वृष्टिमतः शरङ्गा अथर्वभ्यः अश्वथः पायवेदात् मयिराधो विश्वजन्यम् दधानान् भरद्वाजान् साञ्जयो अभ्यायष्ट वनस्पते भवन् गोभिभूया अस्मत्सगा प्रतरणः सुवीराः गोभिः सन्नद्धो असि वीरयस्वास्थाता ते जयतु जेत्वानि दिवस्पृथिव्याः पर्योजमुद्भृतम् वनस्पतिभ्यः पर्याभृतम् सः अपामोज्मानम् परिगोभिरावृतमिन्द्रस्य वज्रम् भविषारथम् यज इन्द्रस्य वज्रो मरुतामनीकम् मित्रस्य गर्भो वरुणस्य नाभिः सेवान्नो हव्यजादिम् जुषाणो देवरथः प्रतीहव्याग्रेभाय
उपश्वासपृथिवीमुनद्याम् पूरुत्रा देवनुताम् विष्टितम् जगत् सदम्बुभे सजूरिन्द्रेण देवैर्दूराद्दवीयो अपसेथ शत्रून् आक्रम्बरबलमोजो नाधानिष्टनिहितुरिता बाधमानः अपप्रोधदुन्दुभे दिक्षुनाजित इन्द्रस्य मुष्टिलशिबीरयस्व आमूलज प्रत्यावर्तयेमाः केतुमद्दुन्दुभिर्वावदीति सहस्रवर्णाश्चरन्ति नो नरोऽस्माकमिन्द्ररथिनो जयन्तु यज्ञायज्ञावो अग्नये गिरा गिराजरक्षसे प्रप्रभजमृतम् जातरे रसम् प्रियम् मित्रम् नरम् शिषम् ऊर्जोरपादम् सहिराजमस्मयुर्दासे महव्यदादये भुवद्वाजेष्वभिता भुवद्रथ उदत्राता तनूनाम् ह्यग्ने अजरो महान् विभास्यर्जुषा अजस्रेण सोजुषा सोऽसुतच्छुते सुधीतिभिः सुधीतिः ममो देवान् यजसि यक्ष्या निषत्तवक्रत्वोदधंसना अर्वाचस्येमृह्यग्ने रसेला स्ववाजोतवंस यमापो अद्रजोपनागर्भमृतस्य विप्रति सहसाजोमसितो जाजते नृभिः पृथिव्याधिसानवि आयः पप्रौ भानुमारोदसी मुखे धूमेन धावते दिवि तिलस्तमोदर्शमूर्म्यास्वास्वारुषोर्षास्यावारुषोर्षा बृहद्भिरग्ने अर्चिभिः शुक्रेण देवसोऽधिरा भरद्वाजे समिधानो यविष्टदेवन्नः शुक्रदीदिः ज्युमत्पावगदीदिः विश्वासाङ्ग्रवदिर्विषमसित्तमग्ने मानुषीणाम् शतम् पूर्भिर्यविष्टपाह्यम् समेद्धारम् शतम् दिवास्तोतृभ्यो ये चतुरति त्वन्नश्चित्रभूत्यावसोराधाम् श्रियोदय अस्य गायस्तमग्ने रचीदासि विदागाधम् तुजेतुनाः पर्षीतो नन्दनायम् पत्रभेट्टमदब्धैरप्रायुत्वभिः अग्नेहेनांसि देव्यायोधिनो देवानिह्वरांसि च आशयायस्तवर्दुघाम् रेणुमजध्वमुपनव्यसावचाः सृजध्वमनवस्फुराम् या श्रद्धायमारुताय स्वभानभेः श्रवो मृत्युदुक्षर या मृलीके मरुताम् तुराणाम् या सुम्मेरे भयावरी भरद्वाजावधुक्षदद्विता धेनुम् च विश्वदोहसमिषम् च विश्वभोजसम् तम् भलिन्द्रम् न सुक्रतुम् वरुणमिव माजिनम् अर्यमनन्नमन्द्रम् सुप्रभोजसम् विष्णम् न स्तूष आदिशे प्रेषम् सद्धो न मारुतम् तु विश्वन्यनर्वाणम् भूषणम् संयथा शरा संसहस्राकारीरश्चर्षणेभ्यः आविर्गूढावसूकरत्सुवेदा नो वसूकरत् आमाभूषन्नुपद्रवसंसीषन्नुते अभिकर्ण आधृणे अधा अर्यो अरातयः मातागम्भीरमुद्रिहो वनस्पतिमसधीर्विहीनीनसः मोतसूरो अहदेवाचनग्रीवा आदधदेवेः धृतेरिवते विक्रमस्तु सख्यम् अच्छिद्रस्य दधन्वतः सुपूर्णस्य दधन्वतः परोहिमत्यैरसि समो देवैरुतश्रिया अभिक्षः पूषन् मृदनासु नस्तमवानूनम् यथा पुरा वामी वामस्य धूतयः प्रणीतयस्तु सुहृता
देवस्य वामरुतो मर्त्यस्य वेदानस्य प्रयज्यवः सद्यश्चिद्यस्य चकृतिः परिद्याम् देवो नैति सूर्याः वेदम् सवोदधिरे नाम यज्ञियम् मरुतो वृत्रहंसवो ज्येष्ठम् वृत्रहंसवः सकृद्धद्यौरजायत सकृद्भूमिरजायत कृष्ण्या दुग्धम् सकृत्वयस्तदन्यो नामुजायते सुषेदनम् सुम्रदन्नव्यसीभिर्गेर्भिर्मित्रावरूणा सुम्नयन्ताः तागमन्तुरयश्रुवन्तु सक्षत्रासो वरुणो मित्रो अग्निः विशो वीसयेद्यमध्वरेष्वदत्तक्रतुलमयुमत्योः दिवस्य सोमग्निम् यज्ञस्य केतुमरुणम् जगध्यै अरुणस्य दुहितराविरूपे स्त्रिभिरन्यापि विशेषूरो अन्या विचस्तुरा विचरन्ति पावके मन्मः श्रुतम् नक्षतरिच्यमाने प्रवायुमच्छा बृहतीम नीला बृहद्रायुम् विश्ववारम् रथप्राम् दुरध्यामानिजिवः पत्यमानः कविः कविमीयक्षसि प्रयज्यो समेव पुच्छरश्विनोर्जोरसो विरुक्मान् मनसा युजानः येन नराना सत्येष युध्यै भक्तिर्याधस्तनया यत्मने च पर्जन्यमाता वृषभा पृथिव्याः पुरीराणि जिन्वतमप्यानि सत्यश्रुतकवयो यस्य दीर्भिर्जगदस्थादर्जगता कृणुध्वम् पारीरवी कन्या चित्रायुः सरस्वती वीरपत्नी धियम् धात् गुणाभिरच्छिद्रम् शरणम् सजोषादुराधर्षम् गृणते शर्मयम् सत् पथस्पथः परीपतिम् वचस्यारामेण कृतो अभ्यानलर्कम् स नो राधश्चुरुधश्चन्द्राग्राह्यम् धियम् शेषधादिप्रपूषा प्रथमपायम् यशसम् प्रयोधाम् सुपायम् देवम् सुगवस्तिमृध्वम् होतायक्षद्यजतम् पस्त्यानामग्निस्तष्टारम् सुगमम् विभावा भुवयस्य वितरम् गीर्भिराधी रुद्रम् दिवा वर्धया रुद्रमत्तौ बृहन्तमिष्टमजरम् सुषुम्नमृथग्भुवेम कविने शितासाः आयुबालः कवयो यज्ञिया सोमरुतो गन्तगृणोपरस्याम् अचित्रम् सिद्धिलिङ्गसारुदन्त इच्छालक्षम् तोमराङ्गिरस्वत् प्रवीराय प्रतपसे तुराजायूचेव पशुरक्षिणस्तम् स विस्पृशति तन्नश्रुतस्य स्त्रिभिर्ननाकम् वचनस्य विपाः योजांसि विगमे पार्थिवानि स्त्रिश्चिद्दुष्कर्मणवे बाधिताय तस्य ते शर्मन्नुपदद्यमाने राजामदेव तन्वा आतनाय तन्नो हिर्बुद्ध्यो अद्भिरर्कैस्तत्पर्वतस्तत्सविताचनोधात् तदोषधीभिरभिरातिषाचो भगः पुरन्दर्जन्वत्प्रराजे नूनो रयम् रथ्यम् दर्शनिप्राम् पूर्वीयम् महर्दस्य गोपाम् क्षयम् दाताजनम् येन जनान् स्पृहो अदेवीरभिचक्रमामविषादे वीरभ्या अस्नवा उवेगो देवीमदीतिन्नमोऽभिर्वणीकाय वरुणम् मित्रमग्निम् अभिक्षरामर्याम् सुसेवम् प्रातम् देवान् सविकारम् भरम् च सुज्योतिषः सूर्यदक्ष विगृह्णनागास्ते सुमहोभिः देवान् धियन्मानो यजतसापः सत्याः सर्वन्तो यजता अग्निजिह्वाः
उदद्या वा पृथिवी क्षत्रमुरुहद्रोदशी शरणम् सूषुम्ये महस्करथो परिभोजसा नोऽस्मेक्षयाय हिरणे अनेहः आनो रुद्रस्य सूनवो नमन्तामद्याहूता सोपसवो धृष्टाः यदि मध्ये महति वा निदातो बाधे मरुतो अन्वामदेवान् निम्नक्षयेषु रोदसीनु देवीषु शक्तिपूषा अभ्यर्थयज्वा श्रुत्वा हवम् मरुतो यध्याया च भूमा रेजन्ते अध्वानि प्रविक्ते अभित्यम् वीरम् गिर्वणसमर्चेन्द्रम् ब्रह्मणा जरिधर्मवेन स्रवदिद्धमुपचस्तवानो रासद्वाजाम् उपमहो गृह्णानः ओमानमापोमानुषीरवृत्तम् धाततोकायतनयाय संयोः यूयम् निष्ठाभिरजो मातृतमा विश्वस्य स्थातुर्जगतो जनित्रीः आनो देवस्य विदात्रायमानो हिरण्यपानिर्यजतो जगम्यात् यो तत्रवान् उषतो न प्रतीकम् योर्नुते दासुषे भार्याणि उदत्तम् दूरो सहसो नो अद्य देवान् अस्मिन्नभ्यरेव वृत्याः स्यामान्ते सरमिद्रातौ तमस्यामग्नेव सा सुवीराः उदत्यामेहमाजज्ञातम् नासत्याधीभिर्युवमङ्गविप्रा अत्रिन्नमहस्तमसोमुक्तम् दूर्वादम् न राजुरितादभीगे तेनो राजोद्युमतो वाजवतो दातारो भूतनृपतः पुरुक्षोः दशस्यन्तो दिव्याः पार्थिवासो भोजाताप्याः मृणता च देवाः तेनो रुद्रः सरस्वती सजोरामेरश्वन्तो विष्णुर्मृणन्तु वाजो रिपुषा वाजो दैव्यो विधाता पर्जन्यापाता विद्यता विषम्नः उदस्य देवस्य पिता भगो नोपान्नपादवदुदानुपप्रीः त्वष्टा देवेभिर्जनीभिः सजो राज्यौर्देवेभिः पृथिवी समुद्रैः उद्रयोहिर्बुद्ध्यः शृणोत्वजैकापात् पृथिवी समुद्रः विश्वे देवाऋता वृधो आहुपानास्तुता मन्द्राः कविशस्ता आवन्तु एवानपातो ममतस्य धीभिर्भरद्वाजा अभ्यर्चन्त्यर्कैः न तुदासो वसवो धृष्टा विश्वे तुदासो भूताय जत्राः उदत्यश्चक्षर्महि मित्रयोराङ्गे प्रियम् वरुणयोरदब्धम् विदस्य शुचिदर्शनमीरम् रुक्मो न दिव उदीताव्ययोर् वेदयस्त्रीणि विदधान्येषाम् देवानाम् जन्म सनुराजविप्राः ऋजुमत्तेषु वृजना च पश्यन्नभिचष्टे सूरो अर्ययेवान् स्तुतपूगो महऋतस्य गोपालदीतिम् मित्रम् वरुणम् सुजातान् अर्यमनम् भगवदब्धदीतीनच्छावोजे सधन्यः पावकान् त्रिशादशः सत्प्राचीन्द्रदब्धान् महोराज्ञः सुपसनस्य दातॄन् यूनः सुक्षत्रान् क्षयतो दिवो नृणादित्यान् याम् जलीजिन्दुभोजु ओष्मितपृथिविमादरध्रुवग्ने भ्रातर्वसवो मृळदानः विश्वादित्याजिते सजोरा अस्मभ्यम् सर्म बहुलम् वियन्त मानोर्गाय लक्ष्ये समस्मा अघायते वीरधताय जत्राः यूयम् निष्ठारथ्यो नस्तनूनाम् यूयम् दक्षस्य वचासो बभूव मा भजेनो अन्यकृतम् भुजे ममादत्कर्मवसभो यच्च यध्वे
विश्वस्य हि क्षयथ विश्वदेवा स्वयम् रिपुस्तन्वम् वीरिष्ट नमयुग्रम् नमावीवासे नमो दाधारपृथिवीमुद्याम् नमो देवेभ्यो नम ईशजेषाम् कृतम् चिदेनो नमसा वीवासे ऋतस्य वो रथ्यः पूतदक्षानुदस्य परश्चरतो अदब्धान् नमोऽभिरुचक्षसोन् विश्वान्वानमे महोजयत्राः ते हि श्रेष्ठवर्चरस्तपूनस्थिरो विश्वानि वितानयन्ति सुक्षत्रासो वरुणो मित्रो अग्निर्वृतधीतयो भग्मराज सत्याः तेन इन्द्रः पृथिवी क्षामवर्धन् पूषा भगो अनीतिः पञ्चजनाः सुधर्मानस्त्वसस्सु नीचावन्तु नः सुत्रात्रासस्सु गोपाः नूर्ध्मानम् दिव्यम् नंसि देवा भारद्वाजस्सु मतिञ्जातिहोता आसानेभिर्यजमानो वियेधैर्देवानाम् जन्मवसूर्युर्वावन्द अपत्यम् वृजिनम् रिवम् सेनमग्ने दुराध्यम् नविष्टमस्य सत्पदे कृधीसुरम् रावानः सोमनोहिकम् सखित्वनाय वा वसुः जहीन्या अत्रिणम् पणिमृगाहिरः योजम् निष्ठासु जानभजिन्द्रज्येष्ठा अभिद्यावः कर्ता नो अध्वन्ना सुगम् गोपा अमा अभिबन्धा मगन्नहि स्वस्तिकामानेहसम् येन विश्वाः परिद्विषो ऋणक्तिविन्ददेवसु न लद्दिवानपृथिव्यानो मन्येन यज्ञेन नोत समीभिराभिः पूज्यम् दुरम् सुम्भा अपर्वतासोनिः यरामदियाजस्य यष्टा अतीवायो मरुतो मन्यते नो ब्रह्मवायः क्रियमाणन्निरित्सात् तपोंषितस्मै विजिनानि सन्तु ब्रह्मद्विषमभितम् सोररुद्यौः किमङ्गत्वा ब्रह्मणः सोमगोपान् किमङ्गत्वाहुरभिषस्तिपान्नाः किमङ्गलः पश्यसि निद्यमानान् ब्रह्मद्विषेतपूरिम् हेतिमस्य अवन्तु मामुरसो जायमाना अवन्तु मा सिन्धभक्तिन्दमानाः अवन्तु मा पर्वतासो ध्रुवासो वन्तु मा विदरो देवहूतौ विश्वदानीम् सुमनसस्यामपश्ये मनुसूर्यमुच्चरन्तम् तथा करत्वसूपगर्भसूनाम् देवाम् ओहानो वसागमिष्ठः इन्द्रोरेष्ठमवसागमिष्ठः सरस्वती सिन्धुभिः पिन्वमाना पर्जन्यो नवोषधीधर्मयो भुरग्निः सुसंसः सुरवः पितेव विश्वे देवासागतसुहृदामजिवम् भवम् एलम् बर्हिर्निषीदत यो वो देवाभृतस्नूना हव्येन प्रतिभूषति तम् विश्व उपगच्छस उपनः सूनभो गिरः शृण्वन्तमृतस्य ये सुमलीका भवन्तु नः विश्वे देवाऋताऋतभिर्भवनश्रुताः जुषन्ताङ्ग्यजम्पयाः स्तोत्रमिन्द्रो मरुद्गणस्तुष्ट्रीमा नित्रो अर्यमा इमा हव्याजूषन्तनः इमन्नो अग्ने अध्वरम् होतर्वयुनसो यज चिकित्वान् दैव्यञ्जनम् विश्वे देवाः शृणुते मन्त्रम् मेजे अन्तरिक्षे य उपद्यभिष्ट ये अग्निजिह्वा भूतभाजजत्रा आरज्यास्मिन् बर्हिषीमादयध्वम् विश्वे देवा मम शृण्वन्तु यज्ञिया उभे रोदसी अपान्नपाच्चमन्म मा भोपचांसि परिचक्षानि वोचम् शृण्वेष्विद्धो अन्तमामदेन
एके दध्मा महिनो अहीमाया दिवो जग्निरे अपासधस्थे ते अस्मभ्यमिषये विश्वमायुः क्षपमुस्रावारिवः सन्तु देवाः अग्निभर्जन्यावतम् धियम् मेऽस्मिन् घरे सुहवासुष्टुतिम्नाः इलामन्यो जनयद्गर्भमन्यः प्रजापतिरिषा धत्तमस्मे स्तीर्णे समिधाने अग्नौ सूक्तेन महानमसा विभासे अस्मिन्नो अद्य विदधे यजत्राश्रे देवा हविषीमादयध्वम् पद्यमुत्पापदस्पते रथम् न वाजसातये धिये पूर्णयुज्महि अधियोनर्यम् वसुवीरम् प्रजददक्षिणम् वामम् गृहपदिम् नय अजित्सन्तम् चिदाघृणे पूर्णम् दानाय चोदय पनेश्चिद्विम्रदामनाः विपथो वाजसातये जिनिः विवृधो जहि साधम् तामुग्रनोधियाः परितृन्धिपणीनामाराया हृदया कवे अथेमस्मभ्यम् रन्धय विपूषन्नारायादुदपनेरिच्छहृदिप्रियम् अथेमस्मभ्यम् रन्धय आलीघगिराग्रेणुपनीनाम् हृदया कवे अथेमस्मभ्यम् रन्धय याम् पूरन् ब्रह्मचोदनीमाराम् बिभर्ष्याघृणे तया समस्य हृदयमारीखगिराग्रेणो याते अष्टागोपसाघृणे पशुसाधनी तस्यास्ते सुम्नमीमहे उदनो घोषणम् धियमश्वसाम् वाजसामुत नृवत्क्रीणुहि पीतये सम्पूर्णम् विदुषानययो अञ्जसानुशासति यये वेदमिति ब्रवत् समुपोष्णागमे महियो गृहाभिशासति इव ये वेति च ब्रवत् पूष्णश्चक्रम् नरिष्यति न कोऽसोपपद्यते नो अस्य व्यथते पविः यो अस्मै हविषा विधन्नतम् पूषा विवृष्यते रथमो विन्दते पशु पूषागा अन्वेदुनः पूषा रक्षत्पर्वतः पूषा वाजम् सनोदुनः पूषन्ननुप्रगायैः यजमानस्य सुन्वतः अस्माकम् स्तुवतामुत माकिन्नेशम् माकीम् वृषम् माकीम् संसारिके वटे अथारिष्टाभिरागहि शृण्वन्तम् पूषणम् भजमिर्यमनष्टवेदसम् ईशानम् राजयीमहे पूषन्तमव्रते भजम् नरिष्येम कदाचन स्तोतारस्तजिहस्मासि परिपूषा परस्ताद्धस्तम् ददातु दक्षिणम् पुनन्नो नष्टमाजतु ये हि वाम् विमुचो न पादाघृणे संसचावहै रथीर्हृतस्य नो भव रथीतमङ्कपर्दिनमीशानम् राजसो महः राजः सखायमीमहे राजोधारास्याघृणे वसो राशिरजास्व धीवतो धीवतः सखा पूषणन्वाजास्वमुपस्तोषामपादिनम् स्वसूर्यो जारमुच्यते माजुर्दिधिषमब्रवम् स्वसर्जारशृणोतुनः भ्रातेन्द्रस्य सखा मम आयासः पूषणम् रथे शृम्भास्तेजनश्रियम् देवम् वागन्तु बिभ्रतः येन मादिते श्रियरम्भादिति पूषणम् न तेन देव आदिते उत घासरचितमः सख्यासप्रतिर्युगा इन्द्रो वृत्राणि जिघ्रते
उतादः परुषेकविसूरश्चक्रम् हिरण्ययम् न्यैरयत्रसीदमः यदत्यत्वा पुरुष्टुतप्रभामदस्रमन्धुमः तत्सु नो मन्वसाधय इमम् च नो गवेषणम् साधये शीषधो गणम् आरात्पूषन्नसि श्रुतः आरे स्वस्तिमीमः आरे अघामुपावसुम् अद्य च सर्वदातये स्वश्च सर्वदातये इन्द्रानुपूषणा वयम् सख्याय स्वस्तये हुवेमवाच सातये सोममन्य उपासदत्तातवे शम्भोः सुतम् करम्भमन्ययिच्छति अजा अन्यस्य बन्धयो हरी अन्यस्य संभृता ताभ्याम् ऋत्वानि जिघ्नते यदिन्द्रो अनयद्वितो महीरवो वृषन्तमः तत्र पूषभवत्सजा ताम् पूष्णः सुमतिम् वयम् रक्षस्य प्रभयामीह इन्द्रस्य चारभामहे उत्पूरणम् युवामहे धीरो निवसारथिः मह्यादिन्द्रम् स्वस्तये शुक्रम् ते अन्यद्य जलम् ते अन्यद्विषुरूपे अहनीद्यौरीमासि विश्वाहि मायावसि स्वधावो भद्राते पूरन्निहरातिरस्तु अजास्वः पशुमावाजपश्चोधियम् जिन्नो भुवाने विश्वे अर्पीतः अष्टाम् पूषासि चिरामुद्वरी वृजः सञ्रक्षा नो भुवानादेव यीयते यास्ते पूषन्नावो अन्तः समुद्रे हिरण्ययेरन्तरिक्षे चरन्ति आभिर्यासि दूत्याम् सूर्यस्य कामेन कृतस्रवरिच्छमानः पूषा सुबन्धुर्दिव आपृथिव्या बृहस्पतिर्मघवादस्मवच्चाः यम् देवासो अदधुः सूर्यायै कामेन कृतम् तपसाम् स्वञ्चम् प्रणुवोचासुतेषु वाम् वीर्या आयानि चक्रसुः अदासो वाम् पितरो देवसत्रवलिङ्गाग्नीजीवासो युवाम् प्रतिच्छामयिमा वामिन्द्राग्ने परिष्ठा समानो वाम् जनिता भ्रातरा युवम् जमाभिहेयमाना गोकिवाम् सुदेशकाम् अश्वासप्ती जिवाराणे इन्द्रान्वा अग्नि अवसेन वज्रिणा वयम् देवाः वामहे यइन्द्राग्नि सुतेषु वाम् स्तवते श्मृता वृथा जोषपाकम् वदनः वज्रहोषिणानदेवा भसतश्चन इन्द्राग्नीको अस्य वाम् देवौ मत्तश्चिकेतति विषूचो अश्वान्निजानयीयत एकः समान आरसे इन्द्राग्नी अपादियम् पूर्वागात् पद्धतीभ्यः हित्वीशिलो जिह्वया वापदच्चरत्रिंशत्पदान्यक्रमीत् इन्द्राग्नीनादिनम् वदेन रोधन्वानि बाह्वोः मानो अस्मिन्माहाधने परावर्तम् गविष्टिषु इन्द्राग्नीतमन्ति माघा अर्यो अराधयः अपद्वेषाम् स्याकृतम् युयुनम् सूर्यादधि इन्द्राग्नीयुवोरपि वसु दिव्यादिपार्थिवा आनजिह प्रयच्छतम् वयम् विश्वायुपोषसम् इन्द्राग्निमुक्तवाहसास्तोमेभिर्हनसुधा विश्वाभिर्गीर्भिरागतमस्य सोमस्य पीतये
स्नथद्भ्रद्रमुदसनो दिवाजमिन्द्रायो अग्निसहूरी सपर्यात् इरज्यन्तावसव्यः सहूरेः सहस्तमासरसावादयन्ता तायोधिष्टमभिगायिन्द्रनो नमपस्वरुषसो अग्नपूर्णा दिशस्वरुषस इन्द्रचित्रा अवोगा अग्ने युवसे नियुत्पान् आवृत्रहणावृत्रभिः सुष्णैरिन्द्रयातनमोभिरग्ने अर्वाक् इमम् राजोभिरगवेभिरिन्द्राग्ने अस्मे भवतमुत्तमेभिः राहुवेलियोलिदम् अग्ने विश्वम् पुराकृतम् इन्द्राग्नेनमर्धतः उग्राभिघनिनामृष इन्द्राग्नेह वामहे तानो मृळातलीदृशे हतो वृत्राण्यार्या हतो दासा निसत्पदी हतो विश्वापद्विषाः इन्द्राग्नेयुवामिने स्तोमा अनुषद पिबलम् शम्भुवासुदम् यावाम् सन्ति पुरुस्पृहो नियुतो दासुषेण इन्द्राग्नीताभिरागतम् ताभिरागच्छतम् नरोपेदम् सदनम् सुतम् इन्द्राग्नी सोमपीतये तमीरिष्वयो अर्जिषावना विश्वापरिष्वजत् कृष्णा कृणोति जिह्वया यदिद्ध आविवादति सुम्नमिन्द्रस्य मर्त्याः जुम्नाय सुतरा अवः तानो वाजवतीरिष आसून्पीपृतमर्वतः इन्द्रमग्निम् च वोढवे उभावामिन्द्राग्नी आहुवज्जा उभाराधसः सहमादयध्यै उभादाराभिषाम् प्राजीनामुभावाजस्य साधये हुवेवाम् आनो गव्येभिरस्वैर्वसव्यैर्वगच्छनम् सखायौ देवौ सख्याय सम्भुवेन्द्राग्नीताः वामहे इन्द्राग्नी सृणसङ्घम् यजमानस्य सुन्वतः बीतम् हव्यान्यागतम् पिबतम् सोम्यम् मधु इयमाद्रभसमृणच्युतम् दिवो दासम् मध्यस्वाय दासुषे यासस्वनन्दमाचखादावसम् पणिन्दाते दात्राणि कपिषा सरस्वती इयम् सुष्मेभिर्भिषकाजीवारुजत्सानो गिरीणाम् तभिषेभिरोर्मिभिः पादावदद्भीमवासेषु वृत्तिभिः सरस्वतीमाविवासे मधीतिभिः सरस्वती देवनिधो निबर्हय प्रजाम् विश्वस्य वृषायस्य मायिनाः उदक्षितिभ्यो वनीरविन्द्रो विषमेभ्यो अश्रवो वाजिनीवति प्रणो देवी सरस्वती वाजेभिर्वाजिनीवति धीनामभित्र्यावतु यस्त्वा देवि सरस्वत्युपभ्रूते धने हिते इन्द्रम् वृत्रसूर्ये त्वम् देवि सरस्वत्यभावाजेषु वादिनि तदा पूषेव नः सनिम् उदस्या नः सरस्वती घोराहिरण्यवर्तनिः वृत्रग्निवष्टिसुष्टुतिम् यस्यानन्दो अह्रूतस्त्वेषश्च विष्णुरम् नमः नमश्चरधिरोरुवत् सा नो विश्वा अधिद्विषस्व श्रीरन्याऋतावली अतन्नहेव सूर्याः उदनः प्रियासु सप्तस्व सासु जुष्टा सरस्वती स्तोम्याभूत् आपपृषीवार्थिवान्युरुरयो अन्तरिक्षम् सरस्वती निदस्पातु त्रिषधस्था सप्तधातुः पञ्च जाता वर्धयन्ति वादेवा
येहव्याभूत् प्रजापतिम्ना महिना सुचेकीते द्युम्ने धीरण्या अपसामपस्तमा तथा इव बृहती विद्भवे कृतोपस्तुत्या चिकिजुषा सरस्वती सरस्वत्यभिनो ने दिवस्योमापस्फरी पयसामानाधग जुषस्व नः सख्यापेस्यातमात्तक्षेत्राण्यलनादिगन्ना सुषेला दिवो अस्य प्रसन्ताश्विना भुवे यजमानो अर्कैः सत्यपुस्राभिष्मो अन्तान्योरतः पर्युरूवरांसि ता यज्ञमासुचिभिश्चक्रमाणारथस्य भानुम् रुरुचूरजोभिः पुरूवरांसि तामिमानापोधन्वान्यजीयासो अग्राय ताहत्यद्भर्तर्यरध्रमुग्रेच्छाधियमोहधस्वस्वरस्वैः मनोजवेभिः सयध्यैव यज्ञसद्धासुषोमर्त्यस्य तानम् व्यासो जरामानस्यानन्वपाभूषतो युगानसप्ति शुभम् रक्षविषमोर्जम् वहन्ताहोता यक्षप्रत्नो अधृग्युवाना तावल्गोधस्सा पूरुषागतमा प्रत्नानव्यासावचसा विवासे या संसतेस्तु भते सम्भाविष्टापभूपदुर्गृणते चित्रराजी ताभृत्यम् विधिरध्यः समुद्रात्मुग्रस्य सूनुमोहसूरजोभिः अनेभिर्योजनेभिर्भुजन्तामलत्रिभिर्नसोभिरुपस्थात् विजयुषारक्षायातमद्रिम् श्रुतम् हवम् मृगणावध्रिमत्याः दशस्यन्दावयवे विप्यधुर्गाविदिच्यमाना सुमतिम् भूरण्यो यद्रोदसी प्रतिभो अस्ति भूमाहेयो देवानामुदमत्यत्र तदादित्यावसवो रुद्र्यासो रक्षो युजेतपूरगम् दधात ययीम् राजानावृधाविदधजो मित्रो वरुणश्चिचेत् गम्भीराय रक्षासे हेतिमस्य द्रोहाय श्रीपचसानवाय अन्धारैष्ठक्रैस्तनयाय भद्रद्युमतायादम् बृहतारथेन सनत्येन त्रियसामत्यस्य वर्षतामपि शीर्षाववृत्तम् आपरमाभिरुतमध्यमाभिर्नियुद्धिर्यातममाभिर्वाग् दृढस्य चिद्गोमातो विव्रजस्य दुरो वर्तम् गृणते चित्रराजी वा अस्यावल्गूरुराज्यदूरो न स्तोमो विदन्नमस्वान् आयो अर्वाङ्गासत्यावरतप्रेष्ठाख्यसो अस्य मन्मन् अरम् मेघन्तमङ्गपालायास्मै गृह्णाना यथापि वासो अन्धः परिहत्यद्भर्तिर्यासो ऋणो न यत्परो नान्तरस्तु दुर्यात् अकारिवामन्धसो वरीमन्नस्तारिभरिः स्वप्रायतमम् उत्तारहस्तो युभयुर्वानन्दाभान्नक्षणम् त्वमद्रयाञ्जन् ऊर्ध्वो वामग्निरद्धरेष्वस्तात्प्रराजिने दियोर्नीघृताची प्रहोदा गोत्तमना पुराणो युक्तयो न सत्याहवीमनन् अधिश्रेजुविजासूर्यस्य रथम् तस्थौ पुरुभुजा सरोजिम् प्रमायाभिर्मालिना भूतमत्रनरामृतूर्णीमम् यज्ञियानाम् युवाम् श्रीभिर्दर्शराभिराभिः सुभे पुष्टिमोहसुः सूर्यायाः प्रभाम्बयो वपुषे लोपत्तन्नक्षद्वाणी सुष्टुताधिष्ण्यावाम्
आपाम्वयोश्वासो महिष्ठा अभिप्रयो नादत्यावहन्तु प्रपाम्रसो मनोजमासर्जीषः प्रेक्षयिषितो अनुपूर्वीः पुरुषाम् पुरुभुजातेष्णम् धेनुम् नैषणम् बिन्वतमसक्राम् स्तुतस्तवामाद्धीषष्टितिश्चरसाश्चये वामनोराजिमग्मन् उतमारिद्रे पुरायस्य रज्ज्वीषु मेले सतम्बे युगे च पक्वा शाण्डोराद्धिरणिनस्मद्दिष्टीन्दशावसाचो अभिराचरिष्वान् संवांशदानादत्या सहस्राश्वानाम् पुरुपन्था गिरेदात् भरद्वाजाय वीरणो गिरेदाद्धता रक्षांसि पुरुषम् सदास्योः आवाम् सुम्ने बलीमान् सूरिभिष्याम् उदुश्रियौषधोचाना अस्थूलवाङ्गोर्मयोरुषन्तः कृणोति विश्वा सुपथा सुगान्यभूदुवस्वीयक्षीणामघोनी भद्रादृक्षपुर्विया विभास्युक्ते शोचिर्भनभोद्यामभक्तन् आविर्वक्षः कुरुषे शुम्भमानोषो देभिरोचमानामहोभिः वहन्ति सीमरुणा सोरुषम् तोगावः सुभरामुर्विया प्रधानाम् अपेदते शूरो अस्ते वशत्रून्बाधते तमो अजिरो न मूढाः सुगोदते सुपथा पर्वते स्वभाते अपस्तरसि स्वभानो स न आवाह पृथिव्यामन्दृष्वेदयम् देवो दुहितरिषयध्यैः स वाहयोक्षभिरातो रोमरम् वरसि जोषमनो त्वम् दीवो दुहितर्याः देवी पूर्वभूतौ मङ्घनादर्शताभूः उत्तेव यश्चिद्वसरेरापत्तन्नरस्तरेऽपि तु भाजोऽव्योष्टौ आसरेवाहसि भूरि वामंशो देवि दाशुषे मत्याय येषास्यानो दुहितादिभोजाः क्षिलीच्छन्ति मानुषीरजीगः या भानुनानुशताराम्या स्वज्ञादिभिरस्तमसस्त्रिहत्तून् विदद्यायुररुणयिद्भिरश्वैश्चित्रम् भान्त्युषसश्चन्द्ररथाः अग्रम् यज्ञस्य बृहतो नयन्तीर्विदाबाधन्ते तमपूर्ण्यायाः स्रवो वाजविणमूर्जम् वहन्तीर्विदाशुषपुषसोमत्याय मघोनीर्वीरमत्पत्यमानावोधातविहतेन रत्नमत्य इदाहिवो विहते रत्नमस्तीदा वीराय दाशुषपुषसः इदा विप्राय जगतेयदुत्थाने क्षमावदेवहसा पुरातीये इदाहियापुरो अद्रिधानो गोत्रागभामङ्गीरसो गृह्णन्ति या अर्केण विदुर्ब्रह्मणा च सत्यानुनाम भवद्देवहूतिः उत्सादीवो दुहितः प्रत्वन्नो भरद्वाजमद्विहतेमघोनि सुवीरम् दयङ्ग्रेणेलीरीह्युरुगायमधीदेहि श्रवो नः वपुर्नदक्षीकिदुषेऽजितस्तु समानम् नाम धेनुपत्यमानम् मर्ते षण्यदोहसे दीपाय सकृच्छुक्रम् दुदुहेन कृष्णरोधाः ये अग्नयो न सोऽसूचन्निधानाद्रिर्यत्रिर्मरुतो वा बृहन्त अरे नमो हिरण्ययासेषाम् साकम् द्रुम्नैः पुंस्येभिश्चभूवन् रुद्रस्य मेरुषः सन्ति पुत्रायांश्चोनुदाध्रिभिर्भरद्यै
विदेहि माता महो महिषासेद्वृष्णिः सुभ्रे ये गर्भमाधात् नयैषम् ते जनुषो यान्वा अन्तः सन्तो वज्राणि पुराणाः निर्यद्गुह्रेषु नयो नयोषमनुश्रिया तन्नामुक्षमाणाः मक्षोनयेषु दोहसे चिदया आनामधिष्णुमारुतम् दधानाः नये स्तौनायासो मह्नानोचित्सुदानुरवायासदुग्रान् तयिदुग्राः सवसा धृष्णुषेण उभे युजन्तरोदसी सुमेके अधस्मैषु रोदसी स्वसो चिरामवत्सुतस्थौ न लोकाः अनेनो वो मरुतो यामो अस्मनस्वश्चेद्यमयचरतीः अनवतो अनभीषूरजस्तोर्विरोदसी वत्स्यायाति साधन्य नास्य भर्तानतरुतान्दस्ति मरुतोऽयमवधवाजसातौ तोके भागो ऋतनजेयमप्सुतव्रजम् धर्तावार्ये अधत्योः प्रचित्रमार्गम् गृह्णते दुरायमारुदाय स्वतवसे भरध्वम् ये जहांसि सहसासहम् ते रेजते अग्ने पृथिवीमहेभ्यः त्रिषीमन्तो अध्वरस्येव दिज्जुत्रिणुच्चवसो जुह्वो अर्चत्र योधुन यो न वीरा भ्राजन्मानो मरुतो अधृष्टाः तम् वृथम् तम् मारुतम् भ्राजदृष्टिम् वृद्धस्य सूनम् हमसा विवासे दिवः श्रद्धायम् च यो मनीषा गिरयो नाप उग्र अस्पृधन् विश्वे रामवत्सरान् ज्येष्ठतमगीर्भिर्मित्रावरुणा वा वृथद्भिः संयारश्मेव यमदुर्जमिष्ठाद्वाजनाङ्कसमा बाहुभिः स्वैः इयम् मद्वाम् प्रस्त्रीणीते मनीषोपप्रिया नमसा बर्हिरच्छ यन्तम् नो मित्रावरुणावधृष्टम् छद्दिर्यद्वाम् अरोध्यम् सुदानु आयातम् मित्रावरुणासु सत्युपप्रिया नमसा हूयमाना संयावप्नस्थो अपसे वजनाक्षुधीयतस्तिद्यदथो महित्वा अश्वानया वाजिना पूतबन्धूरिदायद्गर्भमतिर्भरध्यै प्रजामहि महान्ताजायमाना घोरामर्ताय रिपवेदिजीषः विश्वे यद्वामङ्घनामन्दमानाः क्षत्रम् देवासो अदधुःसजोषाः परियद्भूतो रोदसीचि दुर्वीरम् निःश्वसो अदब्धासो अमूराः ताहि क्षत्रम् धारयेथे अनुद्यो गृह्णेथे सानुमुपमादिवद्योः दृढो नक्षत्रबुधविश्वये वो भूमिमातान्द्याम् धातिनायोः विग्रन्थैरीथे जठरनम् पृणध्या आयत्सद्मसभृदयः पृणन्ति न मृष्यन्ते युवतयो वादावियतयो विश्वजिन्वाभरन्ते ताजिह्वजातवेदम् सुमेधा आयद्वाम् सत्यो आरतिर्हृदेभूत् तद्वाम् महित्वम् भेदान्नावस्तु विमन्दासुषे विचाजिष्टमङ्गाः प्रयद्वाम् मित्रावरुणा स्फूर्धन् प्रियाधामा युवधीता विनन्ति न ये देवासमोषधानमत्ता अयज्ञसा च अप्यो न पुत्राः प्रियद्वासम् कीस्तासो भरन्ते संसन्ति केचिन्निविदो मनानाः आद्वाम् प्रभावसत्यान्युक्तादेवेभिर्यतथो महित्वा अवोरिच्छावाम् छद्दिषो अभिष्टौ युवोर्मित्रावरुणावस्कृधो यु
अनुयद्गावस्फुरानृजित्यम् धृष्णम् यत्र हेवृगणम् युनजन् सृष्टिवायज्ञमुद्यातः सजोरामनुष्वधृक्तबलिरोजध्यै आजयिन्द्रावरुणाभिरे अद्य महे सुम्नाय महावर्तते ताहि श्रेष्ठा देवदाता तुजाशूराणाम् समिष्ठाता हि भूतम् मघोनाम् नम् गिष्ठादि विसुष्णारितेन वृत्रतुरा सर्वासेना तारीणीः नमस्येभिः सूरैः सुम्नेभिरिन्द्रावरुणाचकाना वज्रेणान्यस्य वसाहन्ति वृत्रम् जगत्यन्यो वृजनेषु विप्राः नाश्चयन्नरश्च वा वृधन्त विश्वे देवासो नराम् स्वगूर्ताः प्रैभ्य इन्द्रावरुणामहित्वाद्यौश्च पृथिवीभूतमुर्वी स यत्सुदानस्ववाम् कृतावेन्द्रायो वाम् वर्णदासधित्मन् ईशा सद्भिषस्तनेद्दा स्वान्वम् सद्रयिन्द्रजिवदश्च यम् युवन्ताश्वध्वराज देवालयम् धच्छो वसुमन्तम् पुरुक्षम् अस्मे स इन्द्रावरुणापपिष्यात्मयो भनक्ति वनुषामधस्तीः उतनः सुत्रात्रो देवगोपाः सूरिभ्य इन्द्रावरुणादयिष्यात् येषाम् सुष्मः प्रदानासु सार्वान्वसद्योद्युम्नातिरथेततूरिः नूना इन्द्रावरुणागृणानावृन्तम् रयम् सहस्रवदाय देवा इत्था गृणन्तो महिनः शतद्धोपो न नावादुरितातरेम प्रसम्राजे बृहते मन्मनप्रियमच्च देवाय वरुणाय सप्रथाः अयम् च उर्वीमहिनामयव्रतः कृत्वा विभात्यजरो न शोचिषा इन्द्रावरुणासुतपाभिमम् श्रुतम् सोमम् पिबतम् मद्यम् धृतव्रता युगोदशो अध्वरम् देववीतये प्रतिष्वदमुपायाति पीतये इन्द्रावरुणा मधुमत्तमः सरक्नः सोमः सर्वषणाभिषेधाम् इदम् वामङ्गः परीषिक्तमस्मे आसद्यास्मिन् बर्हिणीमादलेथाम् सम्भाम् कर्मणासमिराहीनोमीन्द्रा विष्णोऽवदस्पादे अस्य जुषेषाम् यज्ञम् द्रवीणम् च धत्तमरिष्टैर्नः पतिभिः पारयन्ता या विश्वासाम् जनिदानामतीनामिन्द्रा विष्णो कलसा सोमधाना प्रभाम् गिरस्वस्य माना अवन्तु प्रस्तोमासो गीयमानासो अर्कैः इन्द्राविष्णो मदपतीमता नामासोमम् जातम् द्रवीयो दधाना संवामञ्जन्वद्भिर्मतीनाम् समम् स्तोमासस्वस्य मानास उक्थैः आवामश्वासो अभिमादिषा इन्द्रा विष्णो सदमादो वहन्तु जुषेथाम् विश्वाहवनामतीनामुपद्ब्रह्माणि शृणुतम् गिरो मे इन्द्रा विष्णो तत्त्वानयाय्यम् वाम् सोमस्य मद गुरुचक्रमासे अग्रेणुतमन्तरिक्षम् वरीयो प्राचतम् जीवसे नोलजांसि इन्द्रा विष्णो अभिरावावृधानाग्राद्वानागमसालातहव्या घृतासुते द्रवीणम् धत्तमस्मे समुद्रस्थः कलशः सोमधानाः इन्द्रा विष्णो पिबतम् मध्वो अस्य सोमस्य दस्राजठरम् नृणेषाम् आवामन्धाम् श्रीमतिराण्यग्मन्नुपब्रह्माणि शृणुतम् हवम् मे
उवाजिज्ञधुर्नपराजयेथेन पराजिज्ञे कदरस्तनैनोः इन्द्रस्य विष्णो यदवस्पृथेथाम् त्रेधा सहस्रम् विदधैरयेथाम् कृतराजीयुगानामभिश्रियोर्विवृच्छीमादुदुघे सुमेधसा या वा पृथिवी वरुणस्य धर्मनाविष्काभिदे अजले भूरिरेदसा असश्चन्ती भूरिधारे पयस्वती घृतम् दुहाते सुकृते शुचिव्रते राजन्ती अस्य भुवनस्य रोदसी अस्मे रेदः सिञ्चतम् जन्मनुर्हितम् यो वा मृजमे क्रमणाय रोदसी मत्तो ददासाधिषणे ससाधरि प्रजाभिर्जायते धर्मणस्त्वलीयोः सिक्तानुरूपाणि संव्रता घृते नद्या वा पृथिवी अभिवृते घृतश्रिया घृतमृजा घृतामृधा पूर्वी पृथ्वीहो त्रिपूर्ये पुरोहिते ते युद्विप्रायीरते सुम्नविष्टये मधुरोद्या वा पृथिवीमीक्षताम् मधुश्च्युता मधुदुघे मधुव्रते दधाने यज्ञम् द्रवीणम् च देवतामहिस्रवो वाजमस्मे वीर्यम् ऊर्जन्नोद्यौश्च पृथिवी च विनिन्दताम् पिता माता विश्वपिता सुतम् सहसा संरराणे रोदसी विश्वसम्भुवा सनिम्भाजम् रयिमस्मे समिन्वताम् उदृष्टदेवस्य विदायीरण्यया बाहू आयम् स्तरवनाय सुक्रतुः घृतेन पाली अभिपृष्टुते मखो युवा सुदक्षो रजसोऽभिधर्मणि देवस्य वयम् स विदुः सवीमनिः श्रेष्ठे स्यामवसूरस्य धावने यो विश्वस्य द्विपदो यश्चतुष्पदो निवेशने प्रतवेयासि भूमनः अदब्धेभिः सविदः पाजुभीष्टम् शिवेभिरद्यपरीपाहिनो गयम् हिरण्यजिह्वस्सु विदाजनव्यासे रक्षामागिर्नो अघसम् सजीषत उदृष्टदेवस्य विदातमूना हिरण्यमालिप्रतिदोषमस्थात् अजो हनुर्यजतो मन्त्रजिह्वादासुषे सुपतिभूति वामम् उदू अयाम् उपवत्तेव बाहू हिरण्यया सविता सुप्रतीका दिवोरोहांस्यरुहत्पृथिव्या अरीरमत्तदयत्कच्चिदभ्वम् वाममद्य स वितर्वाममुष्वो दिवे दिवे वाममस्मभ्यम् सावीः वामस्य हिक्षयस्य देवभूरे रयाधिया वामभाजस्याम इन्द्रासो मामहिषद्वाम् महित्वम् युवम् महानि प्रथमानि चक्रधुः युवम् सूर्यम् विदधसुर्युवम् स्वा अर्विस्वातमांस्यहतम् निदश्च इन्द्रासो मापासय समुषा समुत्सूर्यम् नयसो ज्योतिषासः उपद्याम् स्कम्भधुस्कम्भनेनाप्रधतम् पृथिवीम् मातरम् वि इन्द्रासो मावहीमवः पारिष्ठाम् हसो ऋतनुवान्द्यौरमन्यत प्रार्णाम् शैरयतम् नदीनामासमुद्राणि वप्रथुः पुरूनि इन्द्रासो मामस्वन्दर्निगवामिद्धधुर्भक्षणासु जगृभसुरनाविनद्धमासु ऋतश्चित्रासु जगदीष्वन्तः इन्द्रासो मा युवमङ्गतरुद्रमपत्यसाचम् श्रुत्यम् रराथे युवम् षट्पन्नर्यम् दर्शनेभ्यः संविव्ययः प्रदरामुग्रा
यो अद्रिभित्प्रथमजारुता वा बृहस्पतिराङ्गिरसो हविष्मान् विबर्हद्मा प्रागन्महद्विदानहारोदजीवृषभोरोरवीति जनाय चिद्यजीवतमुलोकम् बृहस्पतिर्देवभूतौ चकार घ्रन्वृत्राणि विपुरो दग्धरीति विघञ्छत्रोन् पवित्रान् पृत्सुसाहन् बृहस्पतिः समदयद्वसूनि महोरजान् गोमतो देवदेवः अपस्युषासान् स्वा अरप्रदीतो बृहस्पतिर्भञ्जमित्रवर्कैः सोमारुद्राधारये सामसूर्या अम्ब्रमाविष्टयो रामश्नुवन्तु दमे दमे सप्तरत्नादधानाशन्नो भूतम् विपदे सञ्चतुष्पदे सोमारुद्राविवेहतम् विषूचीनुमी वाजानो गजमाभिवेश आदे बाधेताम् निर्ऋतिम्बराजैरस्मे भद्रासौ श्रवदानि सन्तु सोमारुद्रा युवमेतान्यस्मे विश्वा तनूषु भेदजानि धत्तम् अवस्यतम् मुञ्जतम् यन्नो अस्ति तनूषु बद्धम् कृतमेनो अस्मत् दिग्मायुधौ दिग्महेदीर्षेवौ सोमारुद्राविहसुरेणः प्रणोमुञ्चतम् वरुणस्य पाशात् गोपायनम् नः सुमनस्य माना जीवोतस्येव भवति प्रतीकम् यद्वर्मीयादिसमुदामुपस्थे अनाविध्यया तन्वाजयत्वम् दत्तावर्मणो महिमाभिवर्तु धन्वानागाधन्वानाजिञ्जायेम धन्वानादीव्राः समदोजयेम धनः शत्रोरपकामङ्ग्रेणो दिषन्वाना सर्वाः प्रतिशोजयेम पक्ष्यन्ति वेदागनीकन्ति कर्णम् प्रियम् सखायम् योगे बलिङ्गेविगणाधियम् दराने पारयन्ति ते आदरन्ति समाने भजोषा मादेव पुत्रम् विदुषामुपस्थे अपशत्रोन्विद्यताम् संविधाने आग्ने इमे विस्फुरन्ति अमित्राणि भक्तीनाम् पिता बहुलस्य पुत्रश्चिष्टाग्रेणो दिशमाना भगत्य युषधिः सङ्गाः प्रदानाश्च सर्वाः पृष्ठे निमध्योजयति प्रसूनः तथेतिष्ठन्नयति वाजिनः पुरो यत्र यत्र कामयाते सुषारथिः अभीयूनाम् महिमानम् पनायतनः पश्चादनु यच्छन्ति रश्मयाः तीव्रान् घोरान् गण्डते वृषभानयोः स्वारथेभिः सह वाजयन्तः अवक्रामन्तः प्रवादैरमित्रान् शिलन्वितत्रोम् गृणाभव्ययन्तः तथवाराणम् गणयजयामयत्रायुधम् निहीतमस्य कर्म तत्रारथमुपधर्मम् सदेव विश्वाः भजन्तु मनश्चमानाः सादृशम् सदः पितरो भयोधा कृच्छेदशक्तीवन्तोदभीराः चित्रसेनादिषु बलामृद्धाः सतो वीरा बुधवो प्रातसाहाः ब्राह्मणानम् पितरः सोम्यादशिवेनोद्यावा पृथिवी अनेकथा पूराणः पादुरिदादिदादिघोरक्षामायन्नो अधनम् दयीधर सुपर्णम् वस्ते भृगो अस्यादन्तो गोभिः सन्नद्धा वदति प्रसूता यत्रासञ्जनिकद्रवन्धिरत्रास्मभ्यमिडाभः शर्मायम् सन् परिरङ्घिनोऽस्मा भवतु नः स्तनोः
शर्म यच्छतु आनङ्गम् दिवाम् वेदाम् जगनाम् कुपजिघ्रते अष्टाजनिप्रदे ततोऽश्वान् समत्सु चोदय अहीरिव भोगैः पर्येति बाहुम् ध्यायायेतिवाघमानः हस्तघ्नो विश्वा वजुनानि विद्वान् पुमान् सम्परीयातु विश्वताः आलात्ताजारुदीर्घतो यस्यायोमुखम् इदम् अर्जन्यरेतसयिष्वैर्देव्यैरहम् नमः अपदृष्टापरापदतलम् ये ब्रह्म संसिते गच्छामि प्रपद्य समामीशान्तम् च नोच्छीलः यत्र बाणाः सम्पतन्ति कुमाराभिविहायीव तत्रानो ब्रह्मणस्पतिरनीतिः शर्म यच्छतु विश्वाहा धर्म यच्छतु मर्माणि ते मर्मनाशादया विदोमस्ताराजामृतेनामोमस्ताम् पुरोर्वरीयो मरुनस्ते कृणोदयम् तन्वानो देवामसन्तु यो यस्वो अरणो यस्तनिष्ठ्यो विधाम् सति देवासमगर्वे